इयम् आकाशवाणी दिल्ली केन्द्रम् संस्कृतसौरभं कार्यक्रमान्तर्गतं वार्ताः श्रूयताम् यस्य विषयः अस्ति ज्योतिषनक्षत्रगणनायां विज्ञानम्। वार्ताकारः आसीत् डॉक्टर उमाशंकरः। वेदचक्षुः किल इदं स्मृतं ज्योतिषम् इत्यादि वाक्यानां माध्यमेन वेदपुरुषस्य नेत्ररूपेण प्रतिबिम्बितम् अस्ति ज्योतिषशास्त्रम्। सामान्य परिभाषानुसारं ज्योतिषशास्त्रं ग्रहनक्षत्राणां गतिः, स्थितिः, परिणामः च सम्बद्धं विज्ञानमिति उच्यते। यथा नरसिंहदैवज्ञे अपि उक्तवान्, ज्योतिषी ग्रहनक्षत्राण्यधिकृत्य कृतो ग्रन्थो ज्योतिषम्। वयं ग्रहनक्षत्राणां माध्यमेन कालस्य विषये ज्ञातुं शक्नुमः, तथा च अस्मिन् परिवर्तनशीलजगति सर्वाधिकं शाश्वतं गतिशीलं च वस्तु काल एव अस्ति। अस्यैव अन्तर्गतं जगतः सर्वाणि कार्याणि कार्यान्वितानि भवन्ति। प्रत्येकस्य जीवस्य कालानुरूपमेव जन्म तथा मृत्युः भवति। यथा वर्णितं, कालः सृजति भूतानि, कालः संहरते प्रजाः। अस्माकं भारतीय संस्कृतौ वेदैः विहितस्य यज्ञस्य शुभकार्यस्य च समग्रा व्यवस्था वेदांगशास्त्रद्वारा सम्पाद्यते। तत्र यज्ञकर्मणानां सफलतायै कालविधानस्य आवश्यकता भवति। कालज्ञानव्यवस्था च ज्योतिषस्य अन्तर्गतं भवति। अतः वेदपुरुषस्य नेत्ररूपेण स्थापितम् इदं ज्योतिषशास्त्रम्। उक्तं च, वेदाः हि यज्ञार्थम् अभिप्रवृत्ताः, कालानुपूर्वा विहिताश्च यज्ञाः, तस्मात् इदं कालविधानशास्त्रम्। यो ज्योतिषं वेद स वेद यज्ञम्। अतः ज्योतिषशास्त्रस्य सार्वत्रिकोपयोगिता महत्त्वं च सिद्धं भवति। ज्योतिषशास्त्रस्य विषयः वेदवत् प्राचीनः अस्ति। पुरा तस्य गणितभागस्य विषये अतीव स्पष्टतया वक्तुं शक्यते यत् वेदेषु तस्य विषये स्पष्टगणनाः प्रदत्ताः सन्ति। प्राचीनभारते ज्योतिषशास्त्रस्य अर्थः ग्रहनक्षत्राणां गतीनां अध्ययनम् अर्थात् ब्रह्माण्डस्य अध्ययनम्। कालान्तरे ज्योतिषशास्त्रे फलितविषयाणां समावेशकारणात् ज्योतिषशब्दस्य अर्थे परिवर्तनं जातम्। अधुना लोके भाग्यदर्शनविज्ञानं मन्यते, किन्तु वर्तमानविज्ञानस्य गणितादयः प्रायः सर्वे विषया ज्योतिषशास्त्रे बीजरूपेण निहिताः सन्ति। प्राचीनकाले गणितं ज्योतिषं च समानार्थकौ पदौ आसताम्। कालान्तरे तस्य त्रयभेदाः अभवन्। यथा सिद्धान्तः, यस्मिन् गणितस्य माध्यमेन ग्रहनक्षत्राणां गतिविषये ज्ञानं प्राप्यते, निर्धारणं च अपि क्रियते। प्रसिद्धाः ग्रन्थाः सूर्यसिद्धान्तः, सिद्धान्तशिरोमणिः, आर्यभट्टीयम् इत्यादयः। होरा, यस्मिन् जन्म आधारेण जन्मपत्रिकायाः निर्माणं क्रियते। प्रसिद्धाः ग्रन्थाः बृहत्पराशर होराशास्त्रम्, फलदीपिका, सारावली इत्यादयः। संहिता, यस्मिन् सिद्धान्तस्य होरायाः च संवेत विवेचनं प्राप्यते, तत्संहिता कथ्यते। प्रसिद्धाः ग्रन्थाः बृहत्संहिता, गर्गसंहिता, वशिष्ठसंहिता इत्यादयः। यः एतान् त्रिभेदान् सिद्धान्त होरा संहिता जानाति स्म, स संहिता पारग इति उच्यते स्म। इत्योपि उच्यते, तिथिर्वासर नक्षत्रे योगः करणमेव च इति पञ्चाङ्गम् आख्यातं व्रतपर्व निदर्शकम्। ज्योतिषशास्त्रस्य ज्ञानं प्राचीनकालात् एव आसीत्। अस्य ज्ञानस्य प्रयोजनं यज्ञ आदि तिथि निर्धारणम् आसीत्। अयनगतिक्रम विविध वैदिक ग्रन्थेषु दृश्यते। यथा पुनर्वसुतः मृगशिरपर्यन्तं ऋग्वेदः, मृगशिरतः रोहिणीपर्यन्तं ऐतरेय ब्राह्मणं, रोहिणीतः कृतिकापर्यन्तं तैत्तिरीय संहिता, धनिष्ठातः श्रवणपर्यन्तं वेदांग ज्योतिषम्। तैत्तिरीय संहितायां प्रकाशितं यत् प्राचीनकाले वसंत विषुवः कृतिका नक्षत्रे पतति स्म। अस्मात् वसंत विषुवात् आरभ्य वैदिक वर्षं मन्यते स्म, परन्तु अयनस्य तु माघमासात् एव गणना कृता। तदनन्तरं शरद विषुव दिवसात् वर्षस्य गणना आरब्धा। एतयोः द्वयोः गणनाः वैदिक ग्रन्थेषु दृश्यते। वैदिक काले कदाचित् मृगशिर नक्षत्रे वसंत विषुवः अपि पतति स्म। बालगंगाधर तिलकः ऋग्वेदात् अनेकानि प्रमाणानि दत्त्वा एतत् सिद्धं कृतवान्। अतः ख्रीष्टात् 5-6 सहस्र वर्ष पूर्वं भारतीयानां नक्षत्रायनादीनां
ज्ञानम् आसीत्। ते यज्ञानां पत्राणि निर्मान्ति स्म इति न संशयः। वराहमिहिरस्य काले अस्मिन् देशे ज्योतिषविषये पञ्चविधाः सिद्धान्ताः प्रचलिताः आसन्। सौरः, पैतामहः, वासिष्ठः, पौलिशः, रोमकश्च। सौरसिद्धान्तसम्बद्धं सूर्यसिद्धान्तं पुस्तकम् अन्यस्य कस्यचित् प्राचीनग्रन्थस्य आधारेण निर्मितं दृश्यते। अस्मात् ग्रन्थात् वराहमिहिर ब्रह्मगुप्तौ च साहाय्यं गृहीतवन्तौ। एतेषु सिद्धान्तग्रन्थेषु ग्रहाणां कोणस्थानसंयोगोदयस्तमादीनां विस्तरेण ज्ञानविधय दत्ताः सन्ति। अक्षांशस्य देशान्तरस्य च विषया वर्णिताः सन्ति। पृथिव्याः अक्षेः परिभ्रमणम् आर्यभट्टः पृथिव्याः अक्षे परिभ्रमणस्य विषये स्वीय ग्रन्थे लिखति। अनुलोमगतिनोऽस्थः पश्यत्यचलं विलोमगं यद्वत् अचलानि यानि तद्वत् सम्पश्यं गनिं लङ्कायाम्। एवं नावोपमया एतत् सिद्धान्तं सिद्धं कृतवान्। ज्योतिषशास्त्रस्य भारतीय कालविभाजनस्य सिद्धान्तः प्रतिपादितम् अस्ति। प्राचीनकाले कालविभाजनम् अत्यन्त सूक्ष्मशैल्या कृतमासीत्। गैलेलियो इत्यनेन प्रथमवारं समयस्य विभाजनं सेकंड इति रूपेण कृतम् आसीत् इति पाश्चात्य मनीषिणाम् अभिमतं। परं च महाभारते उत अन्येषु ज्योतिषग्रन्थेषु द्रष्टुं शक्नुमः यत् सेकंड इत्यस्यापि विभागः कृतो वर्तते। यथा काष्ठा निमेषा 10-5 चैव 30 काष्ठा गणयेत कलां तां 30 कलाश्च अपि भवेन मुहूर्तो भागः कलाया 10 यः स्यात् 30 मुहूर्तं तु भवेद अहश्च रात्रिश्च संख्या मुनिर्भिः प्रणीता मासः स्मृतो रात्रि अहनि च 30 संवत्सरो 12 मास उक्तः संवत्सरे द्वैत्वयने वदन्ति संख्याविदो दक्षिणम् उत्तरश्च। इत्थं दिनमासानां नाम निर्णयार्थं चन्द्रस्य कला ग्रह नक्षत्र गत्याधारेण सम्पूर्णतया वैज्ञानिक पद्धतिः विकसिता आसीत्। कथम् एतत् अतीव सूक्ष्म कालज्ञानम् इति ज्ञात्वा आश्चर्यं सम्भवं भवितुम् अर्हति। अस्य उदाहरणं न केवल वेदांग ज्योतिषशास्त्रे दृश्यते अपितु याज्ञवल्क्य स्मृति इत्यत्र नवग्रहाणां स्पष्टो उल्लेखः अस्ति। सूर्य सोमो महीपुत्रः सोमपुत्रो बृहस्पतिः शुक्रः शनिश्चरो राहुः केतुश्च इति ग्रह स्मृताः। पृथिव्याः परिसीमनं विषये आर्यभट्टीय चतुर्थ प्रकरणे गोलपादे इति ग्रन्थे पृथ्वी वृत्ता इति उल्लिखितम्। स एव जगति प्रथमः ज्योतिर्विद आसीत् येन पृथ्वी स्व अक्षे परिभ्रमति इति सिद्धं कृतम्। तेन एव पृथिव्याः आकारः वेगः परिधिः इति उल्लिखितम्। सूर्यग्रहणस्य चन्द्रग्रहणस्य च कारणं कथं भवति? आर्यभट्टेन सूर्यग्रहणस्य चन्द्रग्रहणस्य च यथार्थ कारणं विवृत्य चन्द्र पृथिव्या छायया ग्रहणं भवति न तु राहु केतु कोपात् इति उक्तम्। तेन प्रस्तावितः यत् सूर्यात् कियत् दूरे चन्द्रः मंगलः बुधः इत्यादय दृश्यन्ते। उत्तर ध्रुवस्य सुमेरुः दक्षिण ध्रुवस्य बडवामुखस्य च स्थिति विषये अपि तेन वर्णितम्। भास्कराचार्यस्य मते चन्द्रग्रहणे चन्द्रः ग्राह्य ग्राहकश्च च छाया वर्तते सा च ग्रन्थेषु भूभा इत्युच्यते। यथा भानोर्बिम्ब पृथुत्वाद् पृथिव्याः प्रभा हि शुच्याग्र्या दीर्घतया शशिकक्षामतीत्य दूरं बहिर्याता। सूर्यग्रहणे रविग्राह्य ग्राहक चन्द्रबिम्बं च अमान्ते सूर्यस्य कक्षायाः अधः स्वकक्षायां स्थितः चन्द्रः सूर्यस्य प्रतिबिम्बं मेघवत् आच्छादयति। भट्टकमलाकरस्य मते आकाशपिण्डेषु सूर्यः एकमात्रः प्रकाशमान ग्रह अस्ति। अन्ये सर्वे सूर्यप्रकाशेन प्रकाशिता भवन्ति। यथा तेजसां गोलकः सूर्य ग्रहण्यम्बुगोलकाः प्रभवन्तो हि दृश्यन्ते सूर्यरश्मि प्रदीपिताः। मानव जीवने ज्योतिषशास्त्रस्य महत्त्वं कथं भवति? ज्योतिषशास्त्रं प्रारम्भाद् एव जीवानां कृते अतीव उपयोगी महत्त्वपूर्णं च अस्ति। मनुष्यस्य जन्मतः मृत्युपर्यन्तं विविध प्रश्नानां समाधानं दत्त्वा सफल
सकल जीवनस्य मार्गं प्रशस्तं करोति। ज्योतिषस्य उपयोगिता जन्मक्षणात् आरभ्यते, यतः आजीवनं मृत्युपर्यन्तं षोडश संस्कारं श्रोत स्मार्त कर्म च कर्तुं शुभकालस्य निर्देशः ज्योतिषं विना न संभवति। कथितम् अस्ति यत् विनैतदखिलं कार्यं श्रोत स्मार्तं न सिद्धयति। आचार्ये लिखितं यत् यथा शिखा मयूराणां नागानां मणयोर्यथा तद्वद् वेदांग शास्त्राणां ज्योतिषं मूर्धनि स्थितम्। इदानीं भवन्तः संस्कृतवार्ताः श्रुतवन्तः, यस्य विषय आसीत् ज्योतिष नक्षत्र गणनायां विज्ञानं। वार्ताकारः आसीत् डॉक्टर उमाशंकरः। इदानीं कार्यक्रमस्य समापनं भवति।